अथ तृतीयोऽध्यायः व्यास उवाच कारणानि बहून्यत्राप्यवतारे हरे किल सर्वेषां चैव देवानाम् अंशावतरणेष्वपि वासुदेवावतारस्य कारणं शृणु तत्त्वतः देवक्याश्चैव रोहिण्या अवतारस्य कारणम् एकदा कश्यपश्रीमान् यज्ञार्थं धेनुमाहरत् याचितोऽयं बहुविधं न ददौ धेनुमुत्तमाम् वरुणस्तु ततो गत्वा ब्रह्माणं जगत प्रभुं प्रणम्यो वाच दीनात्मा स्वदुःखं विनयान्वितः किं करोमि महाभाग मत्तोऽसौ न ददाति गां शापो मया विसृष्टो मयि गोपालो भव मानुषे शापो मया विसृष्टोऽस्मै गोपालो भव मानुषे भार्ये द्वे अपि तत्रैव भवेतां चातिदुःखिते यतो वत्सा रुदन्त्यत्र मातृहीना सुदुःख स्थिताः मृतवत्सादितिस्तस्मात् भविष्यति धरातले कारागारनिवासा च तेनापि बहु दुःखिता व्यास उवाच तच्छ्रुत्वा वचनं तस्य यादो नाथस्य पद्मभूः समाहूय मुनिं तत्र तमुवाच प्रजापतिः कस्मात् त्वया महाभाग लोकपालस्य धेनवः हृता पुनर्न दत्ताश्च किमन्यायं करोषि च जानन्यायं महाभाग परवित्तापहारणं कृतवान् कथमन्यायं सर्वज्ञोऽसि महामते अहो लोभस्य महिमा महतोऽपि न मुञ्चति लोभं नरकदं नूनम् पापाकरमसम्मतम् कश्यपोऽपि न तं त्यक्तुं समर्थः किं करोम्यहं सर्वदैवाधिकस्तस्माल् लोभो वै कलितो मया धन्यास्ते मुनयः शान्ता जितो यैर्लोभयेव च वैखानसैषमपरैः प्रतिग्रहपराङ्मुखैः संसारे बलवाञ्चत्रुर्लोभो मेध्यो वरः सदा कश्यपोऽपि दुराचारः कृतस्नेहो दुरात्मना ब्रह्मापि त्वं शशापाथ कश्यपं मुनिसत्तमं मर्यादारक्षणार्थं हि पौत्रं परमवल्लभम् अंशेन त्वं पृथिव्यां वै प्राप्य जन्म यदो कुले भार्याभ्यां संयुतस्तत्र गोपालत्वं करिष्यसि व्यास उवाच
एवं शप्त कश्यपोऽसौ वरुणेन च ब्रह्मणा अंशावतरणार्थाय भूभारहरणाय च तथादित्यादितिशप्ता शोकसन्तप्तया भृशं जाता जाता विनश्येरं तव पुत्रास्तु सत्त वै। जनमेजय उवाच कस्मादित्या च भगिनी शक्तेन्द्रजननी मुने कारणं वद शापे च शोकस्तु मुनिसत्तम। सूत उवाच पारीक्षितेन पृष्टस्तु व्यासस्सत्यवती सुतः राजानं प्रत्युवाचेदं कारणं सुसमाहितः। व्यास उवाच राजन् दक्षसुते द्वे तु दितिश्चादिति रुत्तमे कश्यपस्य प्रिये भार्ये बभूवतुरुक्रमे अदित्यां मघवापुत्रो यदा भोदति वीर्यवान् तदा तु तादृशं पुत्रं चकमेदिति रोजसा। पतिमाहासितापाङ्गी पुत्रं मे देहि मानद इन्द्रतुल्यं बलं वीरं धर्मिष्ठं वीर्यवत्तमम्। तामुवाच मुनिकान्ते स्वस्था भव मयोदिते व्रतान्ते भविता तुभ्यं शतक्रतुसमः सुतः। सा तथेति प्रतिश्रुत्य चकारव्रतमुत्तमं निषिक्तं मुनिना गर्भं बिभ्राणासुमनोहरं भूमौ चकारशयनं पयोव्रतपरायणा पवित्रा धारणायुक्ता बभूववरवर्णिनी। एवं जातसुसम्पूर्णो यदा गर्भोऽतिवीर्यवान् शुभ्रां सुमतिदीप्ताङ्गीं दितिं दृष्ट्वा तु दुःखिता। मघवत्सदृशपुत्रो भविष्यति महाबलः दित्यास्तदा मम सुतस्ते जोहो जोहीनो भवेत् किल इति चिन्तापरा पुत्रम् इन्द्रं चोवाच मणिनि शत्रुस्तेद्य समुत्पन्नो दिति गर्भेति वीर्यवान्।